शुक्लाम्रधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवरं ध्यायेत् सर्वभुवनं शान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुः विद्धं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। इदानीं पृथक् पृथक्त्वम् इति गुणः। पृथग्व्यवहारा असाधारणकारणं पृथक्त्वम्। अत्र असाधारण इत्यत्र मुद्रणदोषः अस्ति। पृथक् इति व्यवहारं प्रति असाधारणकारणं पृथक्त्वरूपगुणः भवति। स च सर्वद्रव्यवृत्तिर्गुणः। तर्हि पृथक्त्वं नाम किम् इति चेत्, अश्वः गोः पृथक्, नाम गवापेक्षया अश्वः पृथक्। नीरं क्षीरात् पृथक्, नीरं नाम जलं, जलं दुग्धात् पृथक् इत्यादि व्यवहारः अश्वादिगतं कञ्चन धर्ममपेक्ष्य प्रवर्तते। कच कः सः धर्मः इत्युक्तौ पृथक्त्वाख्यः गुणः इति उच्यते। तत्र तर्हि आशंका भवेत्, अत्र पृथक्त्वम् इत्यस्ति, पदार्थाः यदा उक्ताः तदा तु अभावः इत्यपि कश्चन पदार्थः अन्तिमः श्रुतः, एवं स च चतुर्विधः प्रागभावः प्रध्वंसाभावः अत्यन्ताभावः अन्योन्याभावश्चेति इत्यपि श्रुतं। तत्र अन्योन्याभावः इति अस्ति। अन्योन्याभावः नाम घटः पटो न, एवं रीत्या यः विद्यते अनया प्रतीत्या यः ज्ञायते सः अन्योन्याभावः अथवा भेदः इति उच्यते। इदानीम् आशङ्का भवेत्, अश्वः गोः भिन्नः, जलं क्षीरात् भिन्नम् इत्येव खलु अत्रापि अर्थः ज्ञायते। पृथक् इत्यनेनापि भेदः एव खलु बोध्यते। तर्हि भेदः इति अतिरिक्तः अभावः पदार्थः उक्तः, तर्हि तदपेक्षया पृथक्त्वम् इत्ययं गुणः कथं वा भिन्नः भवेत्? नाम अयमपि अतिरिक्तः गुणत्वेन अस्य परिगणना युज्यते वा न वा इति संशयः भवति। अतः तस्य विवरणमत्र दीयते, भेदः भिन्नः पृथक्त्वञ्च भिन्नम् इति। तत् कथम् इति चेत्, अश्वः गौः न भवति, नीरं क्षीरं न भवति। इदानीं पश्यन्तु उभयत्र व्यवहारः कथमस्ति, अश्वः गोः पृथक्, नीरं क्षीरात् पृथक् इत्यस्ति। अश्वः गौः न भवति, नीरं क्षीरं न भवति। न भवति इति नञ् इति उच्यते, न इति नञ् नञ् प्रत्ययः सः इति व्यवहारः। अन्योन्याभावम् अथवा भेदम् अवलम्बते। तत्र न इति निषेधार्थक नञ् भवति। नञ् इत्यस्य कः अर्थः? निषेधः अर्थः। अवधित्वबोधिका तावत् पञ्चमी न भवति, परन्तु पृथगिति व्यवहारे नञ् न भवति, पञ्चमी विभक्तिश्च भवति। अतः पृथक्त्वं न अन्योन्याभावः। तथा च अत्र पञ्चमी कस्मिन्नर्थे भवति इति चेत्, पृथगिति व्यवहारे तु पश्यन्तु कः भेदः अस्ति अनयोः मध्ये इति चेत्, पृथगिति व्यवहारे तु नञ् नास्ति। तत्र पञ्चमी विभक्तिश्च अस्ति, अत्रापि तत्र भेदस्थले तु पञ्चमी नास्ति, नञ् अस्ति इति अयं भेदः। अवधित्वबो तत्र कश्चन भेदः अनेन ज्ञायते। एवं व्यवहारे तु भेदः अस्ति। व्यवहारभेदः किमाश्रितः, नाम किं प्रयुक्तः भवति इत्युक्तौ, व्यवहर्तव्यप्रयुक्तः भेदप्रयुक्तः भवति। नाम व्यवहर्तव्यं नाम किं? व्यवहारविषयः यः अस्ति, तर्हि विषयभेदेन व्यवहारस्य भेदः भवति। तथा च पृथगिति व्यवहारे विषयः पृथक्त्वं न भवति इत्यस्मिन् व्यवहारे विषयः अन्योन्याभावः। अतः अत्र विषययोः भेदात् तत्र प्रतीतेः, नाम शब्दप्रयोगस्यापि भेदः, व्यवहारस्यापि भेदः भवति इति। व्यवहारभेदः एव अत्र प्रमाणं भवितुमर्हति इति आदौ उच्यते। एवमेव इतोपि किञ्चित् अग्रे गत्वा पृथक्त्वं कुत्र अस्ति इति इतोपि नाम स्फुटं नाम ज्ञायते, पृथक्त्वम् अन्योन्याभावः अनयोः कः भेदः इति। एवं नीरक्षीरयोः मेलने नीरं क्षीरात् पृथग् न भवति, नाम जलदुग्धयोः तावत् मेलनं सम्मिश्रणं कृतं। तर्हि तत्र जलस्य क्षीरात् भिन्नतया, नाम पृथक्तया तस्य ज्ञानं तत्र न भवति अस्माकं। नीरक्षीरयोः पृथग् ज्ञानं न भवति, किन्तु
जलं कदापि दुग्धं भवति दुग्धं कदापि जलं न भवति इति स्थितिः तर्हि अत्र पश्यन्तु यदा नीरक्षीरयोः सम्मेलनं जातं तत्र नीरं क्षीरात् न पृथक् किन्तु नीरं क्षीरात् भिन्नं नीरं क्षीरं न भवति तदेव उच्यते अत्र एवं नीरक्षीरयोः मेलने नीरं क्षीरात् पृथक् न भवति सम्मिश्रितत्वात् ते उभे मिलिते परंतु ते उभे परस्परं भिद्येते भेदः नाम कथं तत्र स्वरूपतः कदापि जलं क्षीरं न भवति क्षीरं कदापि जलं न भवति इयं तु वास्तविकी स्थितिः कदापि न व्यभिचरति नाम कदापि अस्य नीरं कदाचित् क्षीरं भवेत् क्षीरं कदाचित् नीरं भवेत् इति कदापि नैव प्रसज्यते किन्तु अनयोः मेलनेन पृथक्त्वं तु नैव भवति इति वक्तुं शक्यते इत्यनेन अत्र स्थलविशेषे नाम उदाहरणविशेषेण अवगम्यते यत् पृथक्त्वं भिन्नम् अन्योन्याभावश्च भिन्नः भेदस्तु अस्ति कयोः नीरक्षीरयोः भेदस्तु अस्ति अतः अपि पृथक्त्वं गुणान्तरम् अतः पृथक्त्वं गुणान्तरम् इति ज्ञायते पृथक्त्वं पुनः द्विविधम् एकपृथक्त्वम् अनेकपृथक्त्वम् इति एकपृथक्त्व अनेकपृथक्त्वभेदेन द्विधा विभज्यते किमपि नास्ति यदि एकः पदार्थः एकस्मात् पदार्थात् पृथक् इति वक्तव्यं चेत् एकपृथक्त्वम् एकः पदार्थः बहुपदार्थेभ्यः पृथक् इति वक्तव्यं चेत् तदा बहुपृथक्त्वं नाना अनेकपृथक्त्वम् इत्युच्यते गौः अश्वात् पृथक् इति एकगतं पृथक्त्वं गवादयः मनुष्यात् पृथक् अथवा नाम अत्र गवादयः मनुष्यात् पृथक् इति यदा उच्यते तदा इत्यादि पृथक्त्वं गवादिषु अनेकेषु अस्ति इत्यतः अनेकेषु विद्यमानं पृथक्त्वम् एकस्मिन् विद्यमानं पृथक्त्वम् इति एवं रूपेण अत्र भेदः भवति तदनेकपृथक्त्वं जातम् अनन्तरं किमस्ति पृथक्त्वसंयोगः संयोगः संयोगः इत्यस्य कथम् उच्यते संयुक्तव्यवहारहेतुः संयोगः सर्वद्रव्यवृत्तिः इति तत्र अयं संयोगः सम्बन्धः इति भवति संयोगोऽपि सर्वद्रव्येषु विद्यते सर्वद्रव्यवृत्तिः इति न्यायमते सम्बन्धः तावद् द्विविधः नाम स्थूलतया उच्यते इदं संयोगः समवायश्चेति तयोः पूर्वं पृथक् स्थितयोः अनन्तरं मेलनं संयोगः यथा हस्ते स्थितं पुस्तकम् आसने स्थाप्यते किमपि नास्ति इदानीं मम हस्तयोर्मध्ये विद्यमानसम्बन्धः कः संयोगसम्बन्धः किमर्थं अत्र मेलनात् प्राक् इमौ द्वौ अपि नाम द्वौ अपि पदार्थौ पृथक्तया भिन्नतया असम्बद्धतया विद्यते अनन्तरं सम्बन्धः सम्पादितः एतादृशः नाम यस्य सम्बन्धस्य उत्पत्तिविनाशौ भवतः सः सम्बन्धः संयोगः भवति अनन्तरं संयोगे कश्चन विशेषः अस्ति यत् संयोगसम्बन्धः द्रव्ययोरेव भवति कदाचिदपि नाम द्रव्यापेक्षया अन्येन पदार्थेन सह द्रव्यस्य वा भवतु अन्यस्य पदार्थस्य वा भवतु संयोगसम्बन्धः न भवति इति विशेषः अत्र ज्ञातव्यः तदेव संयोगश्च समवायश्च तयोः पूर्वं पृथक् स्थितयोः पूर्वं पृथक् स्थितयोः पदार्थयोः अनन्तरं मेलने सति मेलनं कस्मात् भवति नाम केन सम्बन्धेन इत्युक्तौ संयोगसम्बन्धेन यथा हस्ते स्थितं पुस्तकम् आसने स्थाप्यते तत्र आसनपुस्तकयोः संयोगः सम्बन्धः सदा अपृथक् स्थितयोः समवायः सदा अपृथक् स्थितयोः इत्यस्य अयुतसिद्धौ अयुतसिद्धपदार्थयोः मध्ये विद्यमानः सम्बन्धः समवायः इति उच्यते अयुतसिद्धयोः मध्ये इत्यस्य कः अर्थः इति चेत् उत्पत्तिप्रभृतिनाशपर्यन्तं ययोः पदार्थयोः मध्ये सम्बन्धः न नश्यति सर्वदा च अस्ति तयोः पदार्थयोः मध्ये सम्बन्धः समवायः यथा इदानीं पश्यन्तु इदानीम् इदं वस्त्रमस्ति वस्त्रस्य वर्णः कः रूपं किं श्वेतवर्णे अस्ति इति चिन्तयन्तु इदानीं श्वेतवर्णः भिन्नः वस्त्रञ्च भिन्नमस्ति इदं ज्ञायते तथापि कदाचित् वस्त्रेण विना नाम वस्त्रमा अनाश्रित्य कदाचित् केवलश्वेतवर्णस्य कदाचित् प्रतीतिर्भवति वा कदाचित् द्रष्टुं शक्यते वा क्वचित् केवलं रूपं द्रव्यमनाश्रित्य इति न भवति एवमेव रूपं विना किमपि रूपं नास्ति किन्तु इदं द्रव्यं तु ज्ञायते इति पटः इति पटः इत्युच्यते खलु वस्त्रस्य वस्त्रं वा भवतु पटः वा भवतु कदाचित् रूपेण विना अस्ति कदाचित् दृष्टं वा किन्तु ज्ञायते रूपं तत्र भिन्नं द्रव्यञ्च भिन्नम् इति ज्ञायते
तर्हि अत्र पश्यन्तु अस्य वस्त्रस्य उत्पत्ति प्रभृति नाशपर्यन्तं रूपं वस्त्रम् इत्यनयोः मध्ये सम्बन्धः अस्ति स च अविनाशी नाम अविनाभावसम्बन्धः तयोः पृथक्करणं नैव कर्तुं शक्यते रूपस्य परावृत्तिर्जायत पाकवशात् नाम श्वेतवस्त्रं रक्तवस्त्रं रक्तवस्त्र रक्तवर्णेन नाम तस्य परिणामः भवेन्नाम तथापि रूपेण विना किञ्चित् पदा नाम वस्त्रमस्ति इति कदापि न भवति तर्हि तत्र रूपस्य एवं वस्त्रस्य च रूपस्य नाम वर्णस्य एवं वस्त्रस्य च कः सम्बन्धः इत्युक्तौ सः समवायः तर्हि संयोगस्य समवायस्य च भेदः एवं भवति सदा अपृथक् स्थितयोः सदा इत्यस्य कः आशयः इत्युक्तौ नित्यमिति नार्थः उत्पत्तिप्रभृतिनाशपर्यन्तम् अपृथक् स्थितयोः अविनाभावेन विद्यमानयोः पदार्थयोः मध्ये यः सम्बन्धः सः समवायः इत्युच्यते पटस्य तद्गतरूपेण समवायः रूपपटौ कदापि पृथक् कर्तुं न शक्यौ अतस्तयोः समवायः इदं ज्ञायते विवृतमेव अनन्तरं संयोगः भवति द्रव्ययोरेव पूर्वमुक्तं समवायस्तु द्रव्यगुणक्रियासु तिष्ठति इति विवेकः नाम द्रव्ये द्रव्यमस्ति कदाचित् कथं तन्तुषु पटः वस्त्रमस्ति तन्तुपटयोर्मध्ये सम्बन्धः समवायः एवं पटे नाम वस्त्रे रूपमस्ति गुणः अतः तत्र द्रव्यगुणयोर्मध्ये एवं क्रिया इदानीं हस्ते क्रिया अस्ति इदानीं मम हस्ते क्रिया केन सम्बन्धेन विद्यते समवायसम्बन्धेन विद्यते एवमेव जातिः इति सामान्यमित्युक्तं खलु पूर्वं जातिः जातेः तदाश्रय द्रव्यगुणकर्मणां च मध्ये सम्बन्धः समवायः नाम घटेषु घटत्वं पटेषु पटत्वम् इति पटत्वं केन सम्बन्धेन विद्यते समवायसम्बन्धेन विद्यते इति ज्ञातव्यम् अत्र एवमेव विशेषः इत्यपि पूर्वं निरूपितं खलु तत्र विशेष परमाणुविशेषयोः नाम नित्यद्रव्यविशेषयोः इति वक्तुं शक्यते तयोर्मध्ये अपि सम्बन्धः तत्र समवायः इति भवति भवति इदानीं समवायस्य वस्तुगत्या निरूपणं नास्ति इत्यतः तस्मिन् विषये बहु नैव उक्तं किन्तु तथापि इदं ज्ञातव्यं संयोगः द्विष्ठः इति न्यायनयः नाम द्विष्ठः नाम किं द्वयोः पदार्थयोः मध्ये विद्यते इति अर्थः गङ्गा यमुनयोः जायमानसंयोगः एक एव उभयत्र वर्तते संयोगः एकः एव तथापि उभयत्र विद्यते तस्य विवक्षाभेदेन एकः अनुयोगी भवति अपरः प्रतियोगी भवति अत्र यदा सम्बन्धः संयोगः इत्येव नास्ति यः कश्चन सम्बन्धः भवति चेत् तत्र अयं न्यायः कश्चन स्मर्तव्यः आधाराः अनुयोगिनः आधेयाः प्रतियोगिनः इति आधाराः अनुयोगिनः आधेयाः प्रतियोगिनः इदानीम् अहम् इदानीं मम इदानीं पश्यन्तु अत्र हस्ते दूरवाणी अस्ति स्थापिता इदानीं दूरवाण्याः एवं हस्तस्य च सम्बन्धः कः संयोगः किन्तु एकः एव संयोगः दूरवाण्यामप्यस्ति हस्तेऽप्यस्ति अत्र आधारः कः संयोगस्य आधारः कः मम हस्तः एवम् आधेयः नाम हस्तमाश्रित्य एव खलु दूरवाणी विद्यते अतः अयं भवति आधेयः अतः अस्य संयोगसम्बन्धस्य नाम अनयोर्मध्ये विद्यमानसंयोगसम्बन्धस्य दूरवाणी प्रतियोगिभूता हस्तः अनुयोगिभूतः तर्हि अयं सम्बन्धः हस्त अनुयोगिकः दूरवाणी प्रतियोगिकः इत्युच्यते तस्य विवक्षाभेदः एवमेव कदा तत्र विवक्षाभेदेन अपि कदाचित् एवम् इदानीं पश्यन्तु गङ्गायमुनयोः संयोगः एकत्र सङ्गमः भवति खलु तर्हि तत्र सङ्गमे यदा अस्ति तदा आधाराधेयभावः स्फुटं नैव तत्र ज्ञायते कदाचित् न भवति चेत् तथापि संयोगः तु भवति अतः तत्र विवक्षानुरोधेन विवक्षामाश्रित्य एकः एका नदी तत्र अनियोगिभूता अपरा च प्रतियोगिभूता इति भवति अस्य विवक्षाभेदेन एकः अनियोगी अपरः प्रतियोगी भवति गङ्गा यमुनया संयुज्यते इति कथने संयोगस्य अनियोगी गङ्गा प्रथमान्तपदवाच्या गङ्गा इत्युक्तं खलु अतः तदेव तत्र अनियोगी इति स्वीक्रियते प्रतियोगिनी भवति यमुना गङ्गया संयुज्यते इत्युक्तौ विपरीतं किमपि नास्ति अत एव विवक्षाभेदेन इत्युक्तम्
तर गंगा यमुनया संयुज्यते वा यमुना गंगया संयुज्यते वा इत्युक्तो वस्तुगत्या तत्र विवक्षानुरोधेनैव अत्र वक्तव्यम्। तथा च अस्मिन् स्थले प्रथमान्तं यत् पदमस्ति तस्य यः अर्थः तस्य पदार्थस्य संयोग संयुज्यते इति संयोगः खलु उच्यते तादृश संयोगसम्बन्धस्य अनियोगित्वं तृतीयान्तपदोपस्थाप्य पदार्थस्य च प्रतियोगित्वम् इति अत्र अभिप्रेतम्। इत्थं गङ्गायमुनयोः संयोगः एकः एव पुनः संयोगः केन सम्बन्धेन विद्यते इत्युक्तौ उभयत्र समवायेन वर्तते। किमर्थम् एवं वक्तव्यं संयोगस्य पुनः समवायः किमर्थं सम्बन्धः इति चेत् संयोगः गुणः। तर्हि पूर्वमुक्तं द्रव्यस्य गुणेन सह कः सम्बन्धः? समवायसम्बन्धः। अतः अत्र संयोगः एव सम्बन्धः पुनः समवायसम्बन्धेन सम्बध्यते इति वक्तव्यम्। अयं संयोगस्य एकः विशेषः यत् सम्बन्धस्य पुनः सम्बन्धः अपेक्षते इति। अयं च संयोगः अव्याप्यवृत्तिः। अव्याप्यवृत्तिः नाम प्रदेशवृत्तिः, किमपि नास्ति तत्र। सर्वावयव अवच्छेदेन न हि संयोगः भवति। नाम कदाचित् इदानीं पश्यन्तु, एकः वृक्षः अस्ति, वृक्षस्य शाखासु कपिः अस्ति, कपिः। तर्हि वृक्षे कपिरस्ति वा न वा इत्युक्तौ अस्ति, किन्तु वृक्षस्य मूलभागे कपिर्नास्ति। तर्हि इदानीं पश्यन्तु, तत्र वृक्षे कपिसंयोगः अस्ति वा इत्युक्तौ अस्ति, किन्तु कुत्र? शाखासु। वृक्षे शाखायां कपिसंयोगः, न तु वृक्षे मूले कपिसंयोगः। तदा एव वृक्षे मूले कपिसंयोगो नास्ति। तर्हि किं जातं? संयोगस्य कपिसंयोगस्य आश्रयः वृक्ष एव, किन्तु सर्वांशे वृक्षेण सह सः संयोगसम्बन्धः नास्ति। प्रदेशविशेषे नाम शाखात्मकप्रदेशविशेषे एव तत्र संयोगसम्बन्धः अस्ति। अतः इदमेव अव्याप्यवृत्तित्वं नाम। संयोगः अव्याप्यवृत्तिः नाम प्रदेशवृत्तिरित्यर्थः। न एकोऽपि संयोगः पदार्थं व्याप्नोति, नैव व्याप्नोति। शुक्लरूपं पटं व्याप्य तिष्ठति, यथा इदानीं शुक्लरूपमस्ति, पटे क्वचिदंशे शुक्लरूपमस्ति इति वक्तुं शक्यते वा इत्युक्तौ तथा नास्ति। सर्वत्र व्याप्य तिष्ठति रूपं, रूपं व्याप्यवृत्तिगुणः। शुक्लरूप कदा, अतः रूपमिति स्वीकुर्मः, रूपं व्याप्यवृत्तिः गुणः, संयोगः अव्याप्यवृत्तिगुणः। परन्तु पटे हस्तसंयोगः नैव व्याप्य तिष्ठति। पटे हस्तसंयोगः यदा अहम् अत्र संस्थापयामि, तर्हि अस्मिन् वस्त्रे प्रदेशविशेषे एव मम हस्तसंयोगः अस्ति, सर्वत्र हस्तसंयोगः इति नास्ति। पटस्य एकदेशे तिष्ठति, वृक्षे कपिसंयोगः अग्रे भवति, न तथैव शाखासु इति मया उक्तं, मूले न भवति। एवं गृहे मनुष्यसंयोगः एकस्मिन् प्रकोष्ठे भवति, तत्रापि प्रकोष्ठे पुनः एकस्मिन्नेव भागे भवति, सर्वांशे प्रकोष्ठं व्याप्य न तिष्ठति पुरुषः कश्चित्, प्रकोष्ठान्तरे न भवति। अत एव अस्यां पाठशालायां प्रथमप्रकोष्ठे न्यायपाठः प्रचलति इत्युच्यते। पुनः पाठशालायाम् इति वक्तुं शक्यते खलु, पाठशालायां बहवः विभागास्सन्ति, तत्रापि अथवा प्रकोष्ठानाम् आधिक्यमस्ति, नानाप्रकोष्ठानां प्रकोष्ठानि सन्ति, तत्र क्वचित् प्रकोष्ठे न्यायपाठः प्रचलति इति। किमर्थम् उच्यते? तत्रैव मनुष्यसंयोगः अस्ति इत्याशयः, अध्यापकसंयोगः, छात्रसंयोगः, अतः संयोगः अपि तत्र प्रदेशवृत्तिः इति ज्ञायते। अत्र सप्तमीद्वयं श्रूयते, किं? पाठशालायां प्रथमप्रकोष्ठे अथवा वृक्षे शाखायां, वृक्षे मूले इति सप्तमीद्वयं खलु श्रूयते, सप्तमीविभक्तिद्वयं। तदेव, अतः एकेन नाम प्रथम एकं तु तावत् अधिकरणं बोधयति, नाम एका सप्तमीविभक्तिः अधिकरणं बोधयति, अपरञ्च अवच्छेदकं बोधयति। यथा इदानीं पाठशालायां प्रकोष्ठे इत्युक्तं, पाठशाला इयं पाठस्य अधिकरणं, प्रकोष्ठः अवच्छेदकः। नाम किं? पाठशालायां प्रकोष्ठानाम् आधिक्यं, नानात्वमस्ति इत्युक्तं, तर्हि तत्र अन्तर्भूता नाम प्रकोष्ठम् अन्तर्भूतं पाठशालायां, किन्तु आधारस्तु कः? मुख्यतया पाठशाला भवति आधारभूता। अतः अत्र एकदेशांशः अवच्छेदकः इत्युच्यते। यथा वृक्षः भवति वृक्षे शाखायां,
वृक्षः भवति अधिकरणं शाखा भवति अवच्छेदकं तदेव उच्यते वृक्षे अग्रे कपिसंयोगः इत्यत्रापि वृक्षः अधिकरणं अग्रभागः अवच्छेदकः इत्थञ्च यत् क्वचिदधिकरणे किञ्चिदवच्छेदेन वर्तते सः अव्याप्यवृत्तिः तथा च किं जातं वृक्ष कपिसंयोगः वृक्षे यः विद्यते वस्तुगत्या वृक्षे कपिसंयोगः अप्यस्ति कपिसंयोगः नास्त्यपि अतः यस्य पदार्थस्य स्वभावयोः ऐकाधिकरण्यम् एकस्मिन्नेव अधिकरणे स्वं स्वभावश्च यदि विद्येते तर्हि स्वं यदस्ति तत् अव्याप्यवृत्तिर्भवति यथा संयोगः वृक्षे अस्ति वृक्षे नास्ति वृक्षे शाखायाम् अस्ति वृक्षे मूले नास्ति अतः एकस्मिन्नेव अधिकरणे वृक्षे संयोगः अस्ति संयोगः नास्ति अतः संयोग अभावस्य संयोगस्य उभयोः अपि विद्यमानता अस्ति इत्यतः अयं संयोगः अव्याप्यवृत्तिर्भवति किन्तु रूपस्य विपरीतमेव नास्ति यदि रूपम् अस्ति चेत् अस्ति नास्ति चेत् नास्ति द्वेदद्वयी एव गतिः कदाचित् क्वचित् प्रदेशे अस्ति क्वचित् प्रदेशे नास्ति इति न भवति इत्थञ्च यत् क्वचिदधिकरणे किञ्चिदवच्छेदेन वर्तते सः अव्याप्यवृत्तिः अस्यार्थः संयोगः वृक्षे किञ्चिदवच्छेदेन वर्तते शाखावच्छेदेन वर्तते इत्युच्यते किञ्चिदवच्छेदेन नास्ति मूलावच्छेदेन नास्ति नास्ति इत्यनेन किमुच्यते अभावः एव उच्यते एवञ्च यत्र संयोगः भवति तत्रैव तदा तदभावोऽपि भवति तदेवमेव उक्तं स्वस्वभावयोः ऐकाधिकरण्यम् एकस्मिन्नधिकरणे विद्यमानता इत्यर्थः अतः संयोगः सर्वदा स्वभावेन सह तिष्ठति तेन सह तिष्ठति नाम एकस्मिन्नेव अधिकरणे आधारभूते तिष्ठति इत्यर्थः यस्मिन् पटे रूपं भवति तस्मिन् तदभावः न कदापि भवति संयोगस्तु तथा भवति अतः संयोगः स्वात्यन्ताभावसमानाधिकरणः स्वस्य अभावेन सह वर्तते इति यावत् इत्थञ्च स्वात्यन्ताभावसमानाधिकरण्यम् अव्याप्यवृत्तित्वम् इदम् अव्याप्यवृत्तित्वस्य लक्षणमस्ति स्वं कपिसंयोगः स्वात्यन्ताभावः कपिसंयोग अत्यन्ताभावः तस्याधिकरणं वृक्षः तत्रैव च संयोगः अस्ति अतः संयोगः स्वात्यन्ताभावसमानाधिकरणः संयोगस्य तदभावस्य च अधिकरणं समानमित्यर्थः यतः संयोगवत्यपि तदभावः अस्ति अतः संयोगाभावः केवलान्वयी केवलान्वयी इत्यस्य कोऽर्थः केवलान्वयी नाम सर्वत्र विद्यमानः केवलान्वयी केवलं तस्य अन्वयः नाम के तस्य सत्ता सर्वत्र भवति तत् सर्वत्र विद्यते इत्यर्थः तथा च कपिसंयोगाभावः संयोगाभावः कपिसंयोगाभावः नास्ति किमर्थं संयोगाभावः सर्वत्र अस्ति साधारणतया यत्र अभावः विद्यते तत्र प्रतियोगी न भवति इति नियमः नाम यत्र भूतले यदा घटः अस्ति तदा घट अभावः न भवति तर्हि प्रतियोगी नाम घट घटो नास्ति इत्यत्र यः नास्ति इत्युच्यते यस्य वा अभावः तत्र विषयः सः पदार्थः प्रतियोगी इत्युच्यते तथा च प्रतियोग्यधिकरणे अभावः न विद्यते इति सामान्यतया भवति प्रसिद्धं किन्तु संयोगस्तु प्रतियोग्यधिकरणे अपि नाम तस्य अभावः अस्ति नाम घटाधिकरणे घटात्यन्ताभावः नास्ति किन्तु संयोगाधिकरणे संयोगात्यन्ताभावः अस्ति तथा च प्रतियोग्यधिकरणे एव चेत् तदभावः विद्यते तर्हि अन्यत्र सर्वत्र तु सुतरां विद्यते इत्यर्थः अतः सः सर्वत्र विद्यते इति वक्तुं शक्यते जातम् इदानीं संयोगस्य काचित् उत्पत्तिप्रक्रिया उच्यते सोऽयं संयोगः क्रियाजन्यः नाम अत्र इदं ज्ञातव्यम् संयोगः इति यदा कदापि भवति चेत् तत्र नैयायिक अनुरोधेन नाम नैयायिकमतानुरोधेन तत्र काचित् उत्पत्तिप्रक्रिया उच्यते क्षणप्रक्रिया इति उच्यते अत्र प्रथमक्षणे क्रिया द्वितीयक्षणे विभागः तृतीयक्षणे पूर्वदेशसंयोगनाशः चतुर्थक्षणे उत्तरदेशसंयोगः इति अस्ति इदानीं पश्यन्तु मया इदम् उपवस्त्रम् इतः निष्कासयित्वा अत्र स्थापितम् इदानीं किं जातम् आदौ उपवस्त्रे नाम मम हस्ते क्रिया जाता क्रिया किमर्थम् इदं निष्कासयितुं काचित् क्रिया जाता मया इतः निष्कासितं
तर्हि किं जातं क्रिया क्रियातः विभागः जातः विभागः आदौ विभागः जातः तदनन्तरं पूर्वम् इदम् अत्र यथा आसीत् यदा आसीत् तदा कश्चन संयोगः आसीत् खलु मम भुज बाहो बाहु बाहु बाहोः एवं वस्त्रस्य च कश्चन संयोगः सम्बन्धः आसीत् सः पूर्वदेशसंयोगः इति स्वीक्रियताम् अत्र पूर्वदेशसंयोगस्य नाशः जातः अनन्तरम् एवं स्वीकृत्य मया एवं स्थापितम् तर्हि अत्र किं जातम् उत्तरदेशसंयोगः जातः उत्तरदेशसंयोगः जातः तर्हि अत्र उत्तरदेशसंयोगः यः इति यः अस्ति सः संयोगः तर्हि संयोगः यदा कदापि वा भवति इदानीं मया इतः स्वीकृत्य पुनः अत्र स्थापितं चेदपि पुनः मम हस्ते क्रिया ततः अत्र विभागः तदनन्तरम् अत्र विद्यमानवस्त्रस्य एवं किं अस्य स्कन्धस्य च पूर्वदेशसंयोगः यः अस्ति स तस्य नाशः तदुत्तरं पुनः अत्र उत्तरदेशसंयोगः जातः इति एवं रूपेण यदा कदापि वा भवतु संयोगः भवति तत्र प्राक् क्षणत्रया नाम त्रिक्षणात् प्राक् तत्र काचित् क्रिया उत्पद्यत एव अतः संयोगः सर्वदा क्रियाजन्यः इत्युच्यते सोऽयं संयोगः क्रियाजन्यः वृक्षे श्येनः इति इदमुदाहरणं मया इदानीम् उक्तम् अत्र तु अन्यदेव उदाहरणम् उच्यते श्येनः नाम पक्षिविशेषः तथा च वृक्षे श्येनः आगत्य उपविशति तत्र श्येनक्रियया वृक्षे श्येनसंयोगः जायते हस्तद्वयक्रियया हस्तयोः संयोगः जायते अदेव हस्तद्वययोः अत्र तत्र उभयक्रियया संयोगः अयं क्रियाजन्यसंयोगः अयमेकः क्रियाजन्यः संयोगः इत्येकः द्वितीयमस्ति संयोगेन अपरः एकसंयोगेन अपरसंयोगः नाम संयोगजन्यः संयोगः इत्यपि भवति तत्कथम् एकेन संयोगेन अपरसंयोगः उत्पद्यते नाम क्रियाजन्यः संयोगः संयोगजन्यः संयोगः इति द्विविधः संयोगः सः संयोगजसंयोगः इति उच्यते हस्तेन पुस्तकं स्पृश्यते अयं हस्तपुस्तकसंयोगः तेन शरीरपुस्तकसंयोगः जायते एवं हस्तदूरवाणीसंयोगेन शरीरदूरवाणीसंयोगः तथा च अत्र शरीरदूरवाणीसंयोगं प्रति हस्तदूरवाणीसंयोगः कारणम् इति उच्यते किमर्थम् एवमुच्यते हस्तस्य किं शरीराद् भेदोऽस्ति वा इत्युक्तौ वैशेषिकसिद्धान्ते हस्तः शरीराद् भिन्नः किमर्थं हस्तः अवयवः शरीरम् अवयवी अवयवावयविनोः भेदः अस्ति अवयवात् अवयवी उत्पद्यते अतः तावुभौ भिन्नौ अतः पूर्वोक्तस्थले संयोगद्वयं कल्पनीयं नाम हस्तपुस्तकसंयोगात् शरीरपुस्तककायपुस्तकसंयोगः इति वक्तव्यं तयोः प्रथमं हस्तक्रियया पुस्तके संयोगः हस्तक्रियया पुस्तके संयोगः कथम् इत्यत्र मया या प्रक्रिया उक्ता किं संयोगः क्रिया क्रियातो विभागः विभागात् पूर्वदेशसंयोगनाशः ततः उत्तरदेशसंयोगः अनयेन क्रमेण हस्तक्रियया पुस्तकसंयोगे पुस्तके हस्तपुस्तकसंयोगः हस्तसंयोगः जातः इत्यस्य अर्थः सः क्रियाजन्यसंयोगः शरीरे क्रिया नास्ति परन्तु पुस्तकसंयोगः अस्ति इत्यतः सः संयोगः प्रथमसंयोगेन उत्पन्नः एवञ्च हस्तपुस्तकसंयोगेन शरीरपुस्तकसंयोगः उत्पद्यते तदेवं संयोगः भवति द्विविधः क्रियाजन्यः तदेव क्रियाजन्यः संयोगजन्यश्चेति क्रियाजन्योऽपि द्विविधः अन्यतरक्रियाजन्यः उभयक्रियाजन्यः किमपि नास्ति इदम् सुलभमेव अस्ति हस्तद्वयेपि क्रियया अत्र हस्तद्वयस्य संयोगः इदम् उभयक्रियाजन्यः द्वितीयः भवति इदानीं पश्यतु अन्यतरक्रियया इदानीं तत्र उपवस्त्रस्कन्धयोः संयोगस्तु तत्र उपवस्त्रगतक्रियया उत्पद्यते इति वक्तुं शक्यते इति अनन्तरम् अयमेकः नियमः अत्र अस्ति यत् नित्यपदार्थयोः मध्ये संयोगः नाङ्गीक्रियते इति किमर्थम् इति चेत् इदानीं पश्यन्तु गगनं नाम आकाशः सर्वत्र व्यापृतः आत्मापि सर्वत्र विभु इति पूर्वमागतम् अस्माकं विभुपदार्थः इति विभुद्रव्यमिति सर्वत्र व्यापृतं चेत् द्रव्ययोः संयोगः इति पूर्वमुक्तं तर्हि किम् अनयोर्द्रव्ययोर्मध्ये संयोगो भवति वा न वा इति कदाचित् प्रश्नः भवेत् तथा उच्यते गगनं व्याप्तम् आत्मापि व्याप्तः परन्तु तयोः परस्परसंयोगः नास्ति किमर्थं संयोगः क्रियाजन्यः इत्युक्तं खलु तयोः अन्यतरस्यापि क्रिया न जायते सर्वत्र व्यापृते
क्रिया न भवति क्रिया किमर्थम अपेक्षते यदि अप्राप्त प्रदेशं प्रति प्राप्त्यर्थं खलु क्रिया अपेक्षते इदं तु सर्वत्र प्राप्तमेव व्याप्तं नामिदं सर्वत्र अस्ति अतः तत्र क्रिया नैव भवति अतः क्रियाया क्रियां विना संयोगस्य उत्पत्तिर्नास्ति संयोगः क्रियाजन्यः इत्येव खलु उच्यते अतः तयोः संयोगः न कदापि भवति अतः नित्ययोः नित्ययोः न संयोगः इति उच्यते विभुद्वय संयोगः इति भवति नित्ययोः इति मास्तु विभुद्वय संयोगः नैव अङ्गीक्रियते अनन्तरं विभागः संयोगनाशको गुणो विभागः सर्वद्रव्यवृत्तिः संयोगनाशकत्वं विभागस्य लक्षणम् इदं कथम् इति चेत् पूर्वोक्तक्षणप्रक्रियापि अत्र उपयुज्यते क्रिया क्रियातो विभागः विभागात् पूर्वदेशसंयोगनाशः इत्युक्तं खलु तर्हि विभागः पूर्वदेशसंयोगनाशं प्रति कारणं प्रागपेक्षते अस्ति तर्हि विभागेनैव पूर्वदेशसंयोगस्य नाशः भवति रामः आसने उपविष्टः कक्ष्या समाप्त्यनन्तरं जिगमिषति तदा तस्य शरीरे क्रिया उत्पद्यते क्रियया आसनात् तस्य विभागो जायते सति विभागे तस्य आसनेन सह यः संयोगः आसीत् सोऽपि नश्यति क्रिया अत्र विवशन्तु क्रिया क्रियातः विभागः विभागात् पूर्वदेशसंयोगनाशः स पुनः अन्यत्र तिष्ठति तर्हि तत्र किं जातं तत्र पुनः उत्तरदेशसंयोगः जातः यत्र तिष्ठति तद्देशे रामेण सह संयोगः उत्पद्यते सः उत्तरदेशसंयोगः एवञ्च क्रिया क्रियातो विभागाः विभागः विभागात् पूर्वदेशसंयोगनाशः ततः उत्तरदेशसंयोगः इति क्रमः तस्मात् विभागे सति पूर्व पूर्वसंयोगः अवश्यं नश्यति इति संयोगस्य नाशकः भवति विभागः अनेन इदमपि सिद्ध्यति ययोः संयोगः एव नास्ति तयोः विभागोऽपि न भवति धूमशकटं यदस्ति तत् आयासपट्टिकां पट्टिका आयसपट्टिकायां चलति आयस नाम रैल् ट्राक् द्वयोः पट्टिकयोः संयोगः एव नास्ति अतः तयोः विभागोऽपि नास्ति न वक्तव्यः तर्हि यत्र संयोगः पूर्वमासीत् तयोरेव पुनः विभागः नाम किञ्चित् भवति विभक्तौ तर्हि इदं रेल् पट्टी कथं भवति एवमेव भवति कदापि अनयोः संयोगः न कदापि इत्यस्य कः यदा एवमस्ति तदा तु संयोगः नास्ति अतः इमौ द्वौ विभक्तौ इति तत्र प्रतीतिर्न भवति विभक्तौ नाम विभागविशिष्टौ इति नैव वक्तुं शक्यते इति आशयः अत्र इत्थञ्च अजविभागः अजवि नाम नित्यविभागः नित्यसंयोगो वा इति कदापि न भवति इति उच्यते संयोगवद् विभागोऽपि द्विविधः क्रियाजन्यविभागः क्रियाजन्यः विभागजन्यश्च यथा संयोगस्थले उक्तं तद्वदेव संयुक्तौ हस्तौ नमस्क्रियाय नमस्क्रियां कुरुतः तयोः अन्यतरस्मिन् हस्ते उभयोर्वा क्रियायां सत्यां विभागः जायते अयं क्रियाजन्यः विभागः एवं हस्तपुस्तकविभागेन कायपुस्तकविभागः उत्पद्यते अयं विभागजन्यः विभागः तदेव तर्हि एवमारभ्य सङ्ख्यामारभ्य विभागपर्यन्तं ये पञ्चगुणाः तेषां निरूपणम् अत्र समाप्तम्.